श्रुतायै नमः। ज्येष्ठायै नमः। इन्दिरायै नमः। महामायायै नमः। जगत्पृष्ठाधिकारिण्यै नमः। ब्रह्माण्डकोटिसंस्थायै नमः। कामाख्यै नमः। कमलालयायै नमः। कात्यायन्यै नमः। कालातीतायै नमः। कालसंवारहारिण्यै नमः। योगनित्याय योगनिष्ठायै नमः। योगगम्यायै नमः। ॐ तपस्विन्यै नमः। ॐ ज्ञानिरूपिण्यै नमः। ॐ निराकारायै नमः। भक्ताभीष्टफलप्रदायिन्यै नमः। ॐ भूतात्मिकायै नमः। भूतमात्रे नमः। ॐ भूतेश्यै नमः। नमः। षडधारितां शुभवायै नमः। शुभ्रायै नमः। ओशायै नमः। नित्यानन्दायै नमः। हरये नमः। परायै नमः। ॐ आनन्दायै नमः। ॐ सरस्वत्यै नमः। ॐ सर्वगतायै नमः। सर्वाधीशप्रदायिन्यै नमः। ॐ दुर्गाम्बिकायै नमः। बोलो విశ్వపాలిని దుర్గా మాతాకి. అమ్మవారి యొక్క అవతారమైనటువంటి శక్తి అయినటువంటి అమ్మవారు దుర్గాదేవి యొక్క అమ్మవారి యొక్క కుంకుమార్చన అయింది, మహాకాళి అయింది, మహాలక్ష్మి ఐశ్వర్యాయ నమః. ఓం సర్వభూత హితప్రదాయ నమః. ఓం సురభ్యై నమః. ఓం పరమాత్మికాయ నమః. ఓం వాచే నమః. ఓం పద్మాలయాయ నమః. ఓం పద్మాయై నమః. ఓం శుచయే నమః. ఓం స్వాహాయ.